ॐ श्री भवानी अष्टोत्तर शतनामावली ॐ श्री भवान्यै नमः ॐ शिवान्यै नमः ॐ रुद्रान्यै नमः ॐ रुडान्यै नमः ॐ कालिकायै नमः ॐ चण्डिकायै नमः ॐ दुर्गायै नमः ॐ महालक्ष्म्यै नमः ॐ महामायायै नमः ॐ परायै नमः ॐ अम्बिकायै नमः ॐ अम्बायै नमः ॐ अखिलायै नमः ॐ सनातन्यै नमः ॐ जगन्मातृकायै नमः ॐ जगदादाराय नमः ॐ सर्वदायै नमः ॐ सर्वगायै नमः ॐ सर्वायै नमः ॐ सर्वाज्ञै नमः ॐ गौर्यै नमः ॐ सिंहासनासीनायै नमः ॐ कालरात्र्यै नमः ॐ शिनिवार्यै नमः ॐ चिन्मयाय नमः ॐ महाशक्त्यै नमः ॐ विजुल्लताय नमः ॐ अर्धमात्राय नमः ॐ साक्षिण्यै नमः ॐ अलेकायै नमः ं अनुह्यायै नमः वं अनुपमायै नमः वो महिषासुरमद्दिन्यै नमः वो वृत्रासुरनिर्मूलहेतवे नमः वो त्रिनेत्रायै नमः वो चन्द्रचूडायै नमः वों सुराराज्यायै नमः दुर्गायै नमः ओं भ्रमराम्बायै नमः वं चण्यै नमः ओं चामुण्डायै नमः ॐ शिवप्रियायै नमः ओं सिद्धिदायै नमः ओं पर्वतवर्दिन्यै नमः ओं सिंहादिष्टायै नमः ॐ भक्तहृदयाधिष्ठायै नमः ॐ महाविद्यायै नमः ॐ प्रकृत्यै नमः ॐ विकृत्यै नमः ॐ सुकृत्यै नमः ॐ सर्वकृत्यै नमः ॐ नित्यै नमः ॐ निश्चलायै नमः ॐ निरालम्बायै नमः ॐ सर्वाधारायै नमः ॐ सर्वेश्वर्यै नमः ॐ वाग्देवतायै नमः ॐ कलायै नमः ॐ विश्वम्बरायै नमः ॐ विश्वमोहिन्यै नमः ॐ सृष्टिस्थितिलयहेतवे नमः ं सर्वमङ्गलाय नमः वों लावण्यायै नमः वो सौन्दर्यलहर्यै नमः वों आपन्निवारिण्यै नमः वों सर्वतापवारिण्यै नमः वं अमृतमणिताटङ्काय नमः वो गायत्र्यै नमः ॐ गान्धर्वायै नमः ॐ आज्यायै नमः ॐ अभयायै नमः ॐ अजेयायै नमः ॐ अगम्यायै नमः ॐ दुर्गमायै नमः ॐ चिदानन्दलहर्यै नमः ॐ वेदातीतायै नमः ं मणिद्वीपावासायै नमः ओं महत्तरायै नमः ओं जगद्दितभवायै नमः ओं महामत्यै नमः ॐ मेधाय नमः वं स्वादायै नमः वं स्वाहायै नमः ओं वटुप्रियायै नमः दुर्गासुरभञ्जन्यै नमः वो जगत्शरण्याय नमः वं शिवमञ्चस्थिताय नमः वं चिन्तामणिगृहिण्यै नमः वं स्तोत्रप्रियायै नमः वं सदाचारायै नमः वो निर्विचारायै नमः ं निष्कामसेवाप्रियायै नमः वं व्रतरूपायै नमः वों यज्ञमयायै नमः वों यज्ञेशायै नमः वों शिवप्रियायै नमः वं प्राणसारायै नमः वं जगत्प्राणाय नमः वं माज्यन्तरहिताय नमः ॐ इन्द्रकीलाद्रिवासिन्यै नमः ॐ गुणत्रयविवर्जिताय नमः ॐ कोटिसूर्यप्रभायै नमः ॐ श्याम्भव्यै नमः ॐ हिङ्गुल्यै नमः ॐ प्रह्लादिन्यै नमः ॐ वह्निवासिन्यै नमः ॐ पताकिन्यै नमः पञ्चमप्रियायै नमः